श्रीमद्भगवद्गीताय पाठारंभ अखंडमंडलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नं वदनं ध्याये सर्वविघ्नोपशान्तये। नारायणं नमस्कृत्यं नरं चैव नरोत्तमं देवीं सरस्वती व्यासं ततो जयमुदीरयेत्। व्यासं वसिष्ठनप्तारं शक्तेः पौत्रमकल्सम् पराशरात्मजं वन्दे सुकतातं तपोनिधिं। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मविधये वसिष्ठाय नमो नमः। अचतुर्वदनो ब्रह्मा द्विबाहुरपरो हरि आभालोचन शम्भुर्भगवान् वादरायणः। अथ चतुर्थोऽध्याय ज्ञानयोग। श्री भगवानुवाच इमं विवस्वते योगं प्रोक्तवानहमव्ययम् विवस्वान मनवे प्राह मनुरीक्षा कवे ब्रवीत्। एवं परंपरा प्राप्त मिमं राजर्षयो विदुः सकाले नेह महता योगो नष्टः परान्तप। स एवायं मया तेद्य योगः प्रोक्तः पुरातनः भक्तोऽसि मे सखा चेति रहस्यं वेतदूतमम्। अर्जुन उवाच अपरं भवतो जन्म परं जन्म विवस्वतः कथमेतद्विजानीयां त्वमादौ प्रोक्तवानिति। बहूनि व्यतीतानि जन्मानि तव चार्जुन तान्यहं वेद सर्वाणि न त्वं वेत्थि परन्तप। अजोऽपि सन्न्यवयात्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वमधिष्ठाय सम्भवाम्यात्मा मायया। यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहम्। परित्राणाय साधूनां विनाशाय च दुष्कृतं धर्म संस्थापनार्थाय संभवामि युगे युगे। जन्म कर्म च मे दिव्यमेवं जो वेत्ति तत्त्वतः तुक्ता देहं पुनर्जन्म नैति मामेति सोऽर्जुन। वितराग भय क्रोध मन्मया ममुपाश्रिताः बहवो ज्ञान तपसा पुता मद्भावमागताः। जे यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहम्। मम वर्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः। काङ्क्षन्तः कर्मणं सिद्धिं जजन्त इह देवताः क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा। चतुर्वर्णं मया सृष्टं गुणकर्म विभागशः तस्य कर्तारमपि मां विद्या कर्तारमव्ययम्।
न मम कर्माणि लिम्पन्ति न मे कर्म फले स्पृहा इति माञ्जोऽभिजानाति कर्मभिर्न सवध्यते एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव तस्मात् पूर्वैः पूर्वतरं कृतं किं कर्म किमकर्मेति कवयोऽप्यत्र मोहिता तत्ते कर्म प्रवक्ष्यामि यज्ञत्वा मोक्ष्यसे सुहात् कर्मण्यो ह्यपि बोद्धव्यं च विकर्मणः अकर्मणश्च बोद्धव्यं गहना कर्मणो गतिः कर्मण्यकर्मजः पश्येद् अकर्मणि च कर्मजः स बुद्धिमान् मनुष्येषु स युक्तः कृष्णकर्म कृत् यस्य सर्वे समारम्भाः कामसङ्कल्पवर्जिताः ज्ञानाग्निदग्धकर्माणं तमाहो पण्डितं बुधाः त्यक्ता कर्मफलासङ्गं नित्यतृप्तो निराश्रयः कर्मण्यभिप्रवृतोऽपि नैव किञ्चित् करोति सः निराशिजत चितात्मा त्यक्त सर्वपरिग्रह शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम् जदृच्छलाभ सन्तुष्टो द्वन्द्वातीत विमत्सरः समसिद्धावसिद्धौ च कृत्वापि न निबध्यते गतसङ्गस्य मुक्तस्य ज्ञानवस्थितचेतसः यज्ञायाचरतः कर्म समग्रं प्रविलीयते ब्रह्मार्पणं ब्रह्महवि ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिना दैवमेवापरे यज्ञं योगिनः पर्युपासते ब्रह्माज्ञावपरे यज्ञं यज्ञेनैवापजुह्यति सुतादीनिन्द्रियाण्यन्य संयमाग्निषु जुह्यति शब्दादीनि विषयानन्य इन्द्रियाग्निषु जुह्यति सर्वान्द्रियाणि कर्माणि प्राणकर्माणि चापरे आत्मसंयम्य योगोऽग्नौ जुह्यति ज्ञानदीपिते द्रव्ययज्ञस्तपो यज्ञा योगयज्ञस्तथा परे स्वधाय ज्ञानयज्ञाश्च जतयः संचितव्रता अपाने जुह्यति प्राणं प्राणे पानं तथा परे प्राणापानगतिरुद्ध्वा प्राणायामपरायणाः अपरे नियतहरः प्राणान् प्राणेषु जुह्यति सर्वेऽप्यते यज्ञविदो यज्ञक्षेत्री तकल्मषा यज्ञशिष्टामृतो भुजो जानति ब्रह्म सनातनं नायं लोकस्य यज्ञस्य कृतन्यः कुरु सतमा एवं बहुविधा यज्ञा वितता ब्रह्मण मुखे कर्म जान विद्धि तान् सर्वा नेवं ज्ञात्वा विमोक्ष्यसे श्रेयान् द्रव्यमया यज्ञात् ज्ञानयज्ञः परं
तप सर्वं कर्माखिलं पार्थ ज्ञाने परिसमाप्यते तद्विधि प्रणिपातेन परिप्रश्नेन सेवया उपदिक्षन्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः यज्ञत्वा न पुनर्मोहमेवं जास्यसि पाण्डव येन भूतान्यशेषेण द्रक्ष्यस्यात्मन्ययो मयि अपि चेदसि पापिभ्यः सर्वेभ्यः पापकृतमः सर्वं ज्ञानप्लवेनैव ब्रुजीनं सन्तरिष्यसि जथेन्धांसि समधोग्नि भस्मसात् कुरुते अर्जुन ज्ञानाग्निः सर्वकर्माणि भस्मसात् कुरुते तथा न हि ज्ञानेन सदृशं पवित्रमिह विद्यते सत् स्वयं युग संसिदा कालेनात्मनि विन्दति सधावान् लभते ज्ञानं तत्परः संयतेन्द्रियः ज्ञानं लब्धा परं शान्ति मचिरेणाधिगच्छति अज्ञश्चाश्रद्धानश्च संशयात्मा विनश्यति नायं लोकोऽस्ति न परो न सुखं न संशयात्मनः योगसन्न्यास्तकर्माणं ज्ञानसञ्चीन संशयम् आत्मवन्तं न कर्माणि निबध्यन्ति धनञ्जय तस्मात् ज्ञानसम्भूतं हृतस्थं ज्ञानासीनात्मनः चित्तेन संशयं योगमतिष्ठोत्तिष्ठ भारत इति श्री महाभारते श्रीमद्भगवद्गीता उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे ज्ञान योग नाम चतुर्थोऽध्याय विमस्यापि रणे भंगो मुनेरापि मतिभ्रम यदि शुद्धमशुद्धं वा मम दोष न विद्यते नमो ब्रह्मणदेवाय गो ब्रह्मणहिताय च जगद्धिताय कृष्णाय गोविन्दाय नमो नमः रामाय रामभद्राय रामचन्द्राय वेदसे रघुनाथाय नाथाय सीतया पतये नमः श्रीकृष्णार्पणमस्तु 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 हरि ओम तत्सत् हरि ओम तत्सत् हरि ओम तत्सत्।